तत्र चन्द्रोदयस्य उदाहरणं स्वकीयमेव ददाति। करमुदयमहीधरस्तनाग्रे गलिततमः पटलांशुके निवेश्य विकसितकुमुदेक्षणं विचुम्बयति अमरेशदिशो मुखं सुधांशुः। अत्र यस्य रसस्य उद्दीपनविभावः भवति सः तत्स्वरूपवर्णने वक्ष्यते इति अग्रे तद् संदर्भानुसारं सः वक्ष्यति। अत्र समासोक्त्या नायकस्य नायिकायाश्च वर्णनमस्ति। अतः उद्दीपनस्य शृङ्गाररसस्य चन्द्रः उद्दीपनविभावः भवति अस्मिन् पद्ये। अथ अनुभावाः। इदानीं विभावस्य विवरणं तु समाप्तमस्ति। एते अनुभावाः। उद्बुद्धं कारणैः स्वैः बहिर्भावं प्रकाशयन् लोके यः कार्यरूपः सोऽनुभावः काव्यनाट्ययोः। यः खलु लोके सीतादि चन्द्रादिभिः स्वैः आलम्बनोद्दीपनकारणैः रामादेः अन्तरुद्बुद्धं रत्यादिकं बहिः प्रकाशयन् कार्यमित्युच्यते। स काव्यनाट्ययोः पुनः अनुभावः। स्वैः कारणैः उद्बुद्धं भावं बहिः प्रकाशयन् लोके यः कार्यरूपः सः काव्यनाट्ययोः अनुभावः इत्युच्यते। यः खलु लोके सीता चन्द्रादिभिः जने नाम लौकिकदशायां सीतादि आलम्बनैः चन्दनादि समुद्दीपनैः स्वैः आलम्बन उद्दीपनकारणैः रामादेः अन्तः उद्बुद्धं रत्यादिकं बहिः प्रकाशयन् कार्यमिति उच्यते। लोके कार्यमुच्यते तदेव काव्यनाट्ययोः अनुभावः इति उच्यते। कः पुनरसौ इत्याह। अनुभावः नाम कः इति। उक्ता स्त्रीणाम् अलङ्काराः अङ्गजाश्च स्वभावजाः तद्रूपाः सात्विका भावाः तथा चेष्टाः परा अपि। तद्रूपाः नाम इदानीम् अनुभावाः कार्यमित्युच्यते इति उक्तम्। तत्र सात्विकभावाः इत्यपि केचन सन्ति। तद्रूपाः सात्विका भावाः चेष्टाः परा अपि इति अस्ति। उक्ताः स्त्रीणाम् अङ्गजाः स्वभावजाः अलङ्काराः तद्रूपाः सात्विकाः भावाः तथा पराः चेष्टाः अपि तद्रूपाः। तद्रूपाः नाम अनुभावस्वरूपाः इत्यर्थः। सात्विकभावाः अपि अनुभावे एव अन्तर्भवन्ति। तत्र यस्य रसस्य अनुभावः सः तत्स्वरूपवर्णने वक्ष्यते। यतोहि प्रत्येकमपि रसस्य अनुभावाः भिन्नाः भवन्ति। यथा विभावाः भिन्नाः तथैव अनुभावाः अपि। तत्र सात्विकभावाः विकाराः सत्त्वसम्भूताः सात्विकाः परिकीर्तिताः। सत्त्वसम्भूताः विकाराः इत्युक्ते सत्त्वगुणात् यः जातः। नाम सत्त्वं नाम स्वात्मविश्रामप्रकाशकारी कश्चन आन्तरो धर्मः। तस्मात् सत्त्वात् समुद्भवति इति सात्विकाः एते भावाः उच्यन्ते। सत्त्वमात्रोद्भवत्वात् ते भिन्ना अपि अनुभावतः। सत्त्वमात्रोद्भवत्वात् अनुभावतः भिन्नाः भवन्ति। अनुभावाः इति यद्यदुच्यते काव्ये तत्सर्वं सत्त्वगुणादेव जायते इति नास्ति। सत्त्वादपि जायते, रजसोपि जायते, तमसोपि जायते। परन्तु एते गुणाः एते अनुभावाः केवलं सत्त्वादेव जायन्ते इति सात्विकभावाः इति उच्यन्ते। गोबलीवर्धन्यायेन इत्युच्यते।
तत्र सात्विकभावानाम् अनुभावाः नाम स्तम्भादिरूप अनुभावात् भिन्नत्वपक्षे सात्विकाश्च अनुभावरूपत्वात् न पृथगुक्ताः इति अनुभावभिन्नत्वपक्षे तु विभावाः अनुभावाः सात्विका व्यभिचारिणः इति प्राचीनकारिकापि सङ्गच्छते एव। तेन सात्विकभावानां किञ्चित् वैलक्षण्यमेव वर्तते। वस्तुतः भरतस्य रससूत्रे विभावानुभावव्यभिचारसंयोगात् रसनिष्पत्तिः इति अस्ति। तत्र अनुभावेषु सात्विकभावाः अपि अन्तर्भवन्ति। ते अनुभावरूपाः इति हेतोः प्रायः पृथक् नोक्तं भरतमुनिना। ते सात्विकभावाः के इति वदति। स्तम्भस्वेदोऽथ रोमाञ्चः स्वरभङ्गोऽथ वेपथुः वैवर्ण्यमश्रुप्रलय इत्यष्टौ सात्विका स्मृताः। स्तम्भः, स्वेदः, रोमाञ्चः, स्वरभङ्गः, वेपथुः, वैवर्ण्यम्, अश्रु, प्रलयः इति अष्टौ सात्विकाः स्मृताः। तत्र स्तम्भः नाम स्तम्भश्चेष्टा प्रतीघातः भयहर्षामयादिभिः वपुर्जलोद्गमस्वेदः रतिघर्मश्रमादिभिः हर्षाद्भुतभयादिभ्यः रोमाञ्चो रोमविक्रिया पीडाद्यैर्वै स्वर्थं गद्गदं विदुः रागद्वेषश्रमादिभ्यः कंपो गात्रस्य वेपथुः विषादमदरोषाद्यैः वर्णान्यत्वं विवरणता अश्रुनेत्रोद्भवं वारि क्रोधदुःखप्रहर्षजं प्रलयः सुखदुःखानां चेष्टाज्ञाननिराकृतिः। एवं भय हर्ष आमय इत्यादिभिः चेष्टा प्रतिघातः स्तम्भः इति उच्यते। रति घर्म श्रमादिभिः वपुः जलोद्गमः हर्षाद्भुत भयादिभ्यः रोमविक्रिया रोमाञ्चः इति उच्यते। मद सम्मद पीडाद्यैः गद्गदं वैस्वर्यं विस्वरता तदुच्यते। रागद्वेष श्रमादिभ्यः गात्रस्य कंपः वेपतुः विषाद मद रोषाद्यैः वर्णान्यत्वं विवरणता क्रोध दुःख प्रहर्षजं नेत्रोद्भवं वारि अश्रु इत्युच्यते। सुखदुःखाभ्यां चेष्टाज्ञान निराकृतिः प्रलयः। एवं सात्विक भावानां लक्षणमुक्तं विश्वनाथेन। तस्य एकम् उदाहरणं ददाति। तनुस्पर्शादस्या दरमुकुरिते हन्त नयने उदञ्चद् रोमाञ्चं व्रजति जडतामङ्गमखिलं कपोलौ घर्मार्द्रौ ध्रुवमुपरताशेष विषयं मनस्सान्द्रानन्दं स्पृशति झटिति ब्रह्म परमम्। अत्र स्तम्भ स्वेद रोमाञ्च प्रलयाः इत्येतेषां सर्वेषामपि वर्णनम् एकस्मिन्नेव पद्ये वर्तते। ब्रह्मानन्दवत् घनानन्दे प्रलीयते इति। एवं प्रलयः अपि अत्र उक्तः। एवं सर्वेपि अत्रैव एकस्मिन्नेव पद्ये उक्ताः। अग्रे व्यभिचारि भावाः। विशेषादाभिमुख्येन चरणात् व्यभिचारिणः स्थायिनी उन्मग्न निर्मग्नाः त्रयस्त्रिंशच्च तद्भिदाः। विशेषात् आभिमुख्येन चरणात् रसाभिमुखतया चरन्तीति। तथा स्थायिनी उन्मग्न निर्मग्नाः भवन्ति। एते भावाः व्यभिचारिणः इति उच्यन्ते। तेषां भेदाः भवन्ति 33 संख्यया। व्यभिचारि भावाः के इत्येतत् एवम् उद्दिशति। निर्वेदावेग दैन्य श्रम मद जडता औग्र्य मोहौ विबोधः स्वप्नापस्मार गर्वाः मरणमलसतामर्ष निद्रावहिताः
औत्सुक्योन्मादशङ्काः स्मृतिमतिसहिता व्याधिसन्त्रासलज्जा हर्षासूया विषादाः सधृतिचपलता ग्लानिचिन्ता वितर्काः। निर्वेदः, दैन्यं, मदः, औग्र्यं, मोहः, स्वप्नः, अपस्मारः, गर्वः, मरणम्, अलसता, अमर्षः, निद्रा, अवहित्था, औत्सुक्यम्, उन्मादः, शङ्का, स्मृतिः, मतिः, व्याधिः, सन्त्रासः, लज्जा, हर्षः, असूया, विषादः, धृतिः, चपलता, ग्लानिः, चिन्ता, वितर्कः इति एते त्रयस्त्रिंशत् व्यभिचारिभावाः इति कथ्यन्ते। तत्र निर्वेदं वर्णयति। तत्त्वज्ञानादपि ईर्ष्यादेः निर्वेदः स्वावमाननम् दैन्यचिन्ताश्रु निश्वास वैवर्ण्योच्छ्वासितादिकृत्। तत्त्वज्ञानात् ईर्ष्यादेः दैन्य चिंता अश्रु निश्वास वैवर्ण्य उच्छ्वसित इत्यादीनां कारणभूतं भवति। तेन इत्यादिना स्वावमाननं यत् क्रियते स निर्वेदः इति उच्यते। तत्र तत्त्वज्ञानात् निर्वेदस्य उदाहरणं मृत्कुंभ वालुकारन्ध्र पिधान रचनार्थिना दक्षिणावर्तशङ्खोऽयं हन्त चूर्णीकृतो मया। अत्र नितान्त मृत्कुंभ वालुकारन्ध्र पिधानाय महामूल्य दक्षिणावर्त चूर्णीकरणमिव नितान्त तुच्छ सांसारिक भावपूरणाय परम पुरुषार्थ लाभोपयोगी मानव जीवनस्य अतिवाहनम् अतीव अन्यायं जातम् इति यथार्थ ज्ञानेन स्वकर्मणि अवज्ञाकरणात् अत्र निर्वेदः इति वक्तुं शक्यते। एवम् आपत्या पुनः ईर्ष्या उत्कटाशाभङ्गः इत्यतः अपि निर्वेदः जायते। तत्र नीचपुरुषेषु आक्रोशन अधिक्षेप व्याधि ताडन दारिद्र्य इष्टविरह परसम्पद्दर्शनम् इत्यादिभिः उत्तमेषु तु निर्वेदः जायते। अवज्ञादिभिः जनिता विषयद्वेषाख्या रोदनं दीर्घनिश्वास दीनमुखता इत्यादि चित्तवृत्तिः निर्वेदः भवति। आवेगस्य लक्षणम् आवेगः सम्भ्रमस्तत्र वर्षजे पिण्डिताङ्गता उत्पातजे स्रस्तताङ्गे धूमाद्याकुलताग्निजे राजविद्रवजादेस्तु शस्त्रनागादियोजनम् गजादेः स्तम्भकम्पादि आकुलता अनिलात् इष्टात् हर्षाः शुचः अनिष्टात् ज्ञेयाश्चान्ये यथायथम्। एवं सम्भ्रमः आवेगः इति उच्यते। तत्र वर्षजे पिण्डिताङ्गता उत्पातजे अंगे स्रस्तता अग्निजे धूमादि आकुलता राजविद्रवजादेस्तु शस्त्र नागादि योजनम् गजादेः स्तम्भकम्पादि अनिलात् पांस्वादि आकुलता इष्टात् हर्षाः अनिष्टात् शुचः नाम शोकः इत्थम् अन्ये च यथायथं ज्ञेयाः भवन्ति। तत्र शत्रुजः एवं भवति। अर्घ्यमर्घ्यमिति वादिनं नृपं सोनवेक्ष्य भरताग्रजो यतः क्षत्रकोपदहनार्चिषं ततः संदधे द्रशमुदग्र तारकम्। तत्र अर्घ्यम् अर्घ्यमिति वीप्साद्योतितः दशरथस्य परशुराम शत्रुजः आवेगः अत्र ध्वनितः वर्तते। अग्रे दैन्यं दौर्गत्याद्यैः अनौजस्यं दैन्यं मलिनतादिकृत्। दौर्गत्यादैः दुर्गतिः दारिद्र्यादि इत्यादिभिः मलिनतादिकृत्। मलिनता नाम मालिन्यादि कारकं दुःखम् इत्यादि। तत्र अनौजस्यं
निस्तेजसं दैन्यं नाम चित्तवृत्तिः भवति इति ज्ञेयम्। तस्य एकम् उदाहरणं। वृद्धोऽन्धः पतिरेष मञ्चकगतः स्थूणावशेषं गृहं कालोभ्यर्णजलागमः कुशलिनी वत्सस्य वार्तापिनो यत्नात् सञ्चित तैलबिन्दुघटिका भग्नेति पर्याकुला दृष्ट्वा गर्भभरालसां निजवधूं श्वश्रूश्चिरं रोदिति। अत्र तैः कारणैः दैन्यात् दैन्यमिति ज्ञेयम्। श्रमः खेदो रत्यध्वगत्यादेः श्वासनिद्रादिकृत् श्रमः। रति अध्वगतिः इत्यादेः श्वासनिद्रादिकृत् खेदः श्रमः इति उच्यते। तस्य एकम् उदाहरणं। सद्यः पुरी परिसरेऽपि शिरीषमृद्वी सीता जवात् त्रिचतुराणि पदानि गत्वा गन्तव्यमस्ति कियदित्यसकृद्ब्रुवाणा रामाशृणः कृतवती प्रथमावतारम्। अत्र कियद् गन्तव्यम् इति मुहुः कथनात् नाम पुनः पुनः कथनात् सीतायाः अवसादप्रतीतेः श्रमः व्यज्यते। इदानीं मदः सम्मोहानन्दसम्भेदो मदो मद्योपयोगजः अमुना चोत्तमश्चेते मध्यो हसति गायति अधमप्रकृतिश्चापि परुषमु वक्ति रोदिति। मद्योपयोगजः सम्मोहानन्दसम्भेदः मदः इति उच्यते। अमुना नाम एतादृशमदेन उत्तमः किं करोति? शेते केवलं तूष्णीं शयनं करोति। मध्यमः हसति, उत्तमः गायति, अधमप्रकृतिः अपि परुषं वक्ति रोदिति। तत्र उत्तमस्य केवलं तूष्णीं शयनं, पुनः मध्यमः इत्यस्य हसनं गायनम् इत्यादि, अधमप्रकृतेः परुषवचनं रोदनम् इत्यादि मदस्य परिणामः उक्तः। एतादृशं यत् कारयति सः मदः। यथा प्रातिभं त्रिसरकेण गतानां वक्रवाक्यरचना रमणीयः गूढसूचितरहस्यहासः सुभ्रुवां प्रववृते परिहासः। अत्र कामिनीनां हासकारणात् मदः इति उच्यते। हासः इत्येतत्तु मध्यमानां सङ्गच्छते। अत्र कामिनीनां हासकारणः वर्तते मदः। जडता अप्रतिपत्तिर्जडता स्यात् इष्टानिष्टदर्शनश्रुतिभिः अनिमिषनयननिरीक्षण तूष्णीं भावादयः तत्र इष्टानिष्टदर्शनश्रुतिभिः अप्रतिपत्तिः जडता इति उच्यते। तत्र अनिमेषनयन निरीक्षण तूष्णीं भावादयः भवन्ति। तस्य एकम् उदाहरणं कुवलयाश्वचरितम् इति यद् अस्ति विश्वनाथेनैव लिखितं प्राकृतभाषायां वर्तते। तस्मिन् काव्ये वर्तमानम् एकं पद्यमस्ति। तस्य संस्कृतछाया एवमस्ति। केवलं तद् युगलमन्योन्यं निहित सजल मंथर दृष्टि आलेख्यार्पितमिव क्षणमात्रं तत्र संस्थितं मुक्तसंगम्। अत्र परस्परयोः एव इष्टदर्शनेन कर्तव्यमूढतया जडता इति उक्ता। अग्रे उग्रता शौर्यापराधादिभवं भवेच्चण्डत्वमुग्रता तत्र स्वेद शिरः कंप तर्जन ताडनादयः। शौर्यापराधादिभवं चण्डत्वं नाम चण्डस्त्वत्यन्तकोपनः इति उक्तमस्ति कोशे। तदनुसारं चण्डत्वं तु द्विधा सम्भवति। शौर्येणापि सम्भवति, अपराधादपि सम्भवति।
तेन तत्र स्वेद शिरः कंप तर्जन ताडन इत्यादि यद् भवति तस्य कारणीभूतः भावः उग्रता इति उच्यते। प्रणयी सखी सलील परिहास रसाधिगतैः ललित शिरीष पुष्पहननैरपि ताम्यति यत् वपुषि वधाय तत्र तव शस्त्रमुपक्षिपतः पततु शिरस्यकाण्ड यमदण्ड इवैष भुजः। अत्र माधवस्य मालती हनन प्रयास रूपेण अघोरकण्ठस्य अपराधेन उग्रता। अपराधस्तु अत्र वैरिणा यः अपराधः क्रियते तद्दृष्ट्वा प्रचण्डता नाम अत्यन्तं कोपः जायते चेत् सः भावः उग्रता इति ज्ञेयः। मोहः मोहो विचित्तता भीति दुःखावेगानुचिन्तनैः मूर्छनाज्ञानपतन भ्रमणादर्शनादिकृत्। भीति दुःख आवेग अनुचिन्तनैः मूर्छता ज्ञान पतन भ्रमण दर्शनादि कारणं यद् भवति विचित्तता मोहः इति उच्यते। तीव्राभिषङ्ग प्रभवेण वृत्तिं मोहेन संस्तम्भयतेन्द्रियाणाम् अज्ञात भर्तृव्यसना मुहूर्तं कृतोपकारेव रतिर्बभूव। अत्र रत्या अज्ञानकारी भर्तृमरण दुःखजातः मोहः। तदनन्तरं विबोधः निद्रापगम हेतुभ्यो विबोधश्चेतनागमः जृम्भांग भंग नयन मीलनांगावलोककृत्। निद्रापगम हेतुभ्यः चेतनागमः विबोधः निद्रायाः अपगमनं चेतनायाः आगमः विबोधः इति उच्यते। जृम्भा अंगभंग नयनमीलन अंगावलोककृत् एतादृशं जनयति अयं भावः। उदाहरणं चिररति परिखेद प्राप्त निद्रासुखानां चरममपि शयित्वा पूर्वमेव प्रबुद्धाः अपरिचलितगात्राः कुर्वते न प्रियाणाम् अशिथिलभुजचक्राश्लेषभेदं तरुण्यः। अत्र युवतीनां समय नियमात् नयनोन्मीलनकारी चेतनागमः विबोधः इति उक्तः वर्तते। स्वप्नः स्वप्नो निद्रामुपेतस्य विषयानुभवस्तु यः कोपावेग भयग्लानि सुखदुःखादिकारकः। निद्राम् उपेतस्य प्राप्तस्य यः कोपावेग भयग्लानि सुखदुःखादिकारकः विषयानुभवः भवति सः स्वप्नः इति उच्यते। मामाकाशप्रणिहितभुजं निर्दयाश्लेषहेतोः लब्धायास्ते कथमपि मया स्वप्नसन्दर्शनेन पश्यन्तीनां न खलु बहुशो न स्थलीदेवतानां मुक्ता स्थूलास्तरुकिसलयेषु अश्रुलेशाः पतन्ति। अत्र यक्षस्य गगने भुजप्रणिधानकारी प्रियतमारूप विषयानुभवः अत्र स्वप्नः इति उक्तः वर्तते। अपस्मारः मनःक्षेपस्तु अपस्मारः ग्रहाद्यावेशनादिजः भूपात कंप प्रस्वेद फेन लालादिकारकः। ग्रहाद्यावेशनादिजः भूपात कंप प्रस्वेद फेन लालादिकारकः मनःक्षेपः अपस्मारः इति उच्यते। आश्लिष्टभूमिं रसितारमुच्चैः लोलद्भुजाकार बृहत्तरंगं फेनायमानं पतिमापगानाम् असावपस्मारिणम् आशशंके। अत्र संभाव्यमान ग्रहावेशादिजातः भूपातः फेनादिकारकः उपमानव्यक्तेः अपस्मारः। अग्रे गर्वः गर्वो मदः प्रभाव श्री विद्या सत्कुलतादिजः अवज्ञा सविलासांग दर्शन अविनयादिकृत्। तत्र प्रभाव श्री विद्या सत्कुलता इत्यादिभिः जातः
अवज्ञा सविलास अंगदर्शन अभिनयादिकृत् मदः गर्वः इति उच्यते। तत्र शौर्यस्य गर्वस्य उदाहरणं दत्तमस्ति। धृतायुधो यावदहं तावदन्यैः किमायुधैः यद्वा न सिद्धमस्त्रेण मम तत्केन साध्यताम्। शराद्यैः अंगपतनादिकृत् जीवत्यागः भवति मरणम् अग्रिम भावः। धृतायुधो यावदहम् इत्यादि शौर्यगर्वे तु शौर्यजातम् आत्मप्रशंसाकारी अहंकारः अत्र गर्वः इति उक्तः। शराद्यैः अंगपतनादिकृत् जीवत्यागः मरणं भवति। उदाहरणं राममन्मथ शरेण ताडिता दुस्सहेन हृदये निशाचरी गन्धवद् रुधिर चन्दनोक्षिता जीवितेश वसतिं जगाम सा इति अस्ति। अत्र शराघातेन निधनं मरणम् इति उच्यते। वस्तुतः मरणम् इत्ययं भावः आत्यन्तिक जीवनत्यागं न वदति इत्यपि केचन वदन्ति। कश्चन भावः सः मरणम् इत्येतत्। सुप्रसिद्धत्वात् अनर्थत्वाच्च एतद् नोच्यते सामान्यतः काव्येषु। तथैव शृङ्गाराश्रयावलम्बनेन मरणे व्यवसायमात्रम् उपनिबन्धनीयम्। मरणदशां प्रति दशा नाम आसन्न मरण दशा वर्णनीया, परन्तु आत्यन्तिक प्राणत्यागः इत्येतत्तु काव्यादिषु न युज्यते इति बहवः अभिप्रयन्ति। अग्रे तु आलस्यं श्रमगर्भाद्यैः जाड्यं जृम्भासितादिकृत्। श्रमगर्भाद्यैः जृम्भासितादिकृत् जाड्यम् आलस्यमिति उच्यते। न तथा भूषयत्यङ्गं न तथा भाषते सखीं जृम्भते मुहुरासीना बाला गर्भभरालसा। अत्र बालायाः जृम्भ उपवेशनकारी आलस्यम् इत्युक्तम्। अग्रे अमर्षः निन्दाक्षेपापमानादेः अमर्षो अभिनिविष्टता नेत्रराग शिरःकंप उत्तर्जनादिकृत्। तस्य निन्दा आक्षेप अपमानादेः अभिनिविष्टता अमर्षः इति उच्यते। तत्र किं किं जायते अमर्षेण? नेत्रराग शिरःकंपः भ्रूभङ्गः तर्जनादिकं जायते क्रियते। यस्य अमर्षः वर्तते सः एतत् सर्वं करोति। तस्य उदाहरणं भवति प्रायश्चित्तं चरिष्यामि पूज्यानां यो व्यतिक्रमात् नत्वेव दूषयिष्यामि शस्त्रग्रह महाव्रतम्। अत्र परशुरामस्य शस्त्रत्याग अक्षमरूप प्रतिज्ञावचनम् अमर्षः इति ज्ञेयम्। अग्रे निद्रा चेतस्सम्मीलनं निद्रा श्रम क्लम मदादिजा जृम्भाक्षि मीलनोच्छ्वास गात्रभंगादि कारणम्। श्रम क्लम मद इत्यादिभिः जाता जृम्भः भवति। निद्रा यदि भवति तर्हि पुनः अक्षिनिमीलनम् उच्छ्वासः पुनः गात्रभङ्गः एतादृशं जायते। एतादृशानां कारणं यद् भवति निद्रा नाम भावः चेतस्सम्मीलनम् इति उच्यते। सार्थकानर्थकपदं ब्रुवति मन्थराक्षरम् निद्रार्धमीलिताक्षी सा लिखिते वास्ति मे हृदि। अत्र संभाव्यमान रतिश्रमजाता अक्षिनिमीलनकारिणी नायिकायाः निद्रा इति निद्रारूपभावः अत्र वर्णितो वर्तते। अवहिता भय गौरव लज्जादेः हर्षाद्याकार गुप्तिरवहिता व्यापारांतर सक्त्यन्यथावभाषण विलोकनादिकरी।
ಭಯ ಗೌರವ ಲಜ್ಜಾದೇಹಿ ವ್ಯಾಪಾರಾಂತರ ಸಕ್ತಿ ಅನ್ಯಥಾ ಅವಭಾಷಣ ವಿಲೋಕನಾದಿ ಕರಿ ಹರ್ಷಾದೆ ಆಕಾರ ಗುಪ್ತಿ ಅವಹಿತ ಗೋಪನ ಯಹ ಭಾವಃ ವರ್ತತೆ ಹರ್ಷಾದಿ ತತ್ ಗೋಪಯಿತ್ವಾ ಅಗ್ರೆ ಅನ್ಯದೇವ ಯತ್ ಕ್ರಿಯತೆ ಅವಹಿತ ಯಥಾ ಅನ್ಯೇ ದ್ರಷ್ಟುಂ ನ ಶಕ್ನುವಂತಿ ತಥಾ ಏವಂ ವಾದಿನಿ ದೇವರ್ಷೌ ಪಾರ್ಶ್ವೇ ಪಿತುರಧೋಮುಖಿ ಲೀಲಾಕಮಲಪತ್ರಾಣಿ ಗಣಯಾಮಾಸ ಪಾರ್ವತಿ ಇತ್ಯೇತತ್ ತಸ್ಯ ಉದಾಹರಣಂ ವರ್ತತೆ ಅತ್ರ ಲೀಲಾಕಮಲಪತ್ರಗಣನಾ ವ್ಯಾಜೇನ ಮುಖ ಪ್ರಫುಲ್ಲತಾರೂಪ ಹರ್ಷಾಕಾರಸ್ಯ ಗೋಪನ ಪಾರ್ವತಿ ಕರೋತಿ ಇತಿ ಪಾರ್ವತ್ಯಾಹ ಅವಹಿತ ಅತ್ರ ವರ್ಣಿತ ಔತ್ಸುಕ್ಯಂ ಇಷ್ಟಾನವಾಪ್ತೇಃ ಔತ್ಸುಕ್ಯಂ ಕಾಲಕ್ಷೇಪ ಅಸಹಿಷ್ಣುತಾ ಚಿತ್ತತಾಪತ್ವರಾ ಸ್ವೇದ ದೀರ್ಘ ನಿಶ್ವಸಿತಾಧಿಕೃತ್ ಇಷ್ಟ ಅನವಾಪ್ತೇಃ ಅಪ್ರಾಪ್ತಿಃ ಇತ್ಯರ್ಥಃ ಅನವಾಪ್ತಿಃ ಕಾಲಕ್ಷೇಪ ಅಸಹಿಷ್ಣುತಾ ಔತ್ಸುಕ್ಯಮಿತಿ ಭವತಿ ಚಿತ್ತತಾಪ ತ್ವರಾ ಸ್ವೇದ ದೀರ್ಘ ನಿಶ್ವಾಸ ಇತ್ಯಾದಿ ಜಾಯತೆ ಯದಿ ಔತ್ಸುಕ್ಯಮಸ್ತಿ ಭಾವಃ ತದಾ ಏತತ್ ಸರ್ವಂ ಜಾಯತೆ ತತ್ರ ಯಃ ಕೌಮಾರಹರಃ ಸ ಏವ ಹಿವರಃ ತಾ ಏವ ಚೈತ್ರಕ್ಷಪಾಃ ಇತ್ಯಸ್ಮಿನ್ ಪದ್ಯೆ ಚೇತಸ್ ಸಮುತ್ಕಂಠತೆ ಇತಿ ಯದಸ್ತಿ ತತ್ರ ಉತ್ಕಂಠ ಔತ್ಸುಕ್ಯಂ ವರ್ಣಿತಮಸ್ತಿ ಅತ್ರ ಯತ್ ಕಾವ್ಯಪ್ರಕಾಶಕಾರೇಣ ರಸಸ್ಯ ಪ್ರಾಧಾನ್ಯಂ ಇತ್ಯುಕ್ತಂ ತದ್ ರಸನಧರ್ಮಯೋಗಿತ್ವಾತ್ ವ್ಯಭಿಚಾರಿ ಭಾವಸ್ಯಾಪಿ ರಸಶಬ್ದವಾಚ್ಯತ್ವೇನ ಗತಾರ್ಥಂ ಮಂತವ್ಯಂ ಅತ್ರ ಸ್ಫುಟೋ ನ ಕಶ್ಚಿದಲಂಕಾರಃ ರಸಸ್ಯ ಹಿ ಪ್ರಾಧಾನ್ಯಾತ್ ನಾಲಂಕಾರತಾ ಇತಿ ಕಾವ್ಯಪ್ರಕಾಶಕಾರೇಣ ಅಸ್ಯ ಪದ್ಯಸ್ಯ ವೃತ್ತೌ ಉಕ್ತಮಸ್ತಿ ಪರಂತು ಅತ್ರ ವಸ್ತುತಃ ರಸಸ್ಯ ಹಿ ಪ್ರಾಧಾನ್ಯಾದಿತ್ಯತ್ರ ರಸ ಇತಿ ಶಬ್ದೇನ ಅತ್ರ ತು ಔತ್ಸುಕ್ಯ ರೂಪ ಭಾವಃ ಆಸ್ವಾದ್ಯತೆ ಇತಿ ವಿಶ್ವನಾಥಸ್ಯ ಮತಂ ಆಸ್ವಾದ್ಯತ್ವಾತ್ ರಸಃ ತಸ್ಯಾಪಿ ರಸತ್ವಂ ಸಂಗಚ್ಛತೆ ಯತೋ ಹಿ ರಸ್ಯತೆ ಇತಿ ರಸಃ ಆಸ್ವಾದ್ಯತೆ ಇತಿ ರಸಃ ಇತ್ಯೇವ ರಸಸ್ಯ ವ್ಯುತ್ಪತ್ತಿಃ ಉಕ್ತಾ ವರ್ತತೆ ಅತಃ ಅತ್ರ ಆಸ್ವಾದ್ಯತೆ ಔತ್ಸುಕ್ಯ ಭಾವಃ ತೇನ ರಸಾದಿಃ ಇತಿ ಯದ್ ಉಕ್ತಮಸ್ತಿ ತದತ್ರ ಪರಿಗಣನೀಯಂ ಅತ ಉನ್ಮಾದಃ ಚಿತ್ತಸಮ್ಮೋಹ ಉನ್ಮಾದಃ ಕಾಮಶೋಕ ಭಯಾದಿಭಿಃ ಅಸ್ಥಾನ ಹಾಸ ರುದಿತ ಗೀತ ಪ್ರಲಪನಾದಿಕೃತ್ ಕಾಮ ಶೋಕ ಭಯಾದಿಭಿಃ ಚಿತ್ತಸಮ್ಮೋಹಃ ಯಹ ಜಾಯತೆ ಸಹ ಉನ್ಮಾದಃ ಅಸ್ಥಾನ ಹಾಸ ರುದಿತ ಗೀತ ಪ್ರಲಪನಾದಿಕೃತ್ ನಾಮ ಏತೇಷಾಂ ಕಾರಣೀಭೂತಃ ಭಾವಃ ಅಯಂ ಭವತಿ ಉನ್ಮಾದಃ ಭ್ರಾತರ್ದ್ವಿರೇಫ ಭವತಾ ಭ್ರಮತಾ ಸಮಂತಾತ್ ಪ್ರಾಣಾಧಿಕಾ ಪ್ರಿಯತಮಾ ಮಮ ವೀಕ್ಷಿತಾ ಕಿಂ ಬ್ರೂಷೆ ಕಿಮೋಮಿತಿ ಸಖೆ ಕಥಯಾಶು ತನ್ಮೇ ಕಿಂ ಕಿಂ ವ್ಯವಸ್ಯತಿ ಕುತೋಸ್ತಿ ನ ಕೀದೃಶೀಯಂ ಅತ್ರ ಭ್ರಮರಸ್ಯ ಪ್ರತ್ಯುತ್ತರದಾನ ಅಕ್ಷಮತ್ವಂ ಭ್ರಮರಸ್ತು ಪ್ರತ್ಯುತ್ತರಂ ದಾತುಂ ನ ಶಕ್ನೋತಿ ಯಥಾರ್ಥ ಜ್ಞಾನಕರಣ ಅಸಾಮರ್ಥ್ಯಾತ್ ಪರಂತು ಭ್ರಮರಃ ಪ್ರತ್ಯುತ್ತರಂ ದಾತುಂ ನ ಶಕ್ನೋತಿ ಇತಿ ಜ್ಞಾತುಂ ಅಯಂ ನ ಶಕ್ನೋತಿ ಅತಃ ಉಕ್ತವಿಧ ಪ್ರಲಾಪಕಾರಿ ನಾಯಕಸ್ಯ ಕಾಮಜನಿತಃ ಅಯಂ ಉನ್ಮಾದಃ ಅಗ್ರೆ ಶಂಕಾ ಪರಕ್ರೌರ್ಯಾತ್ಮ ದೋಷಾದ್ಯೈಃ ಶಂಕಾ ಅನರ್ಥಸ್ಯ ತರ್ಕಣಂ ವೈವರ್ಣ್ಯ ಕಂಪ ವೈಸ್ವರ್ಯ ಪಾರ್ಶ್ವಾಲೋಕಾಸ್ಯ ಶೋಷಕೃತ್ ಪಾರ್ಶ್ವಾಲೋಕ ಆಸ್ಯ ಶೋಷಕೃತ್ ಇತಿ ಪರಕ್ರೌರ್ಯಾತ್ಮ ದೋಷಾದ್ಯೈ ಪರಕ್ರೌರ್ಯ ಆತ್ಮದೋಷಃ ತಥೈವ ಅನರ್ಥಸ್ಯ ತರ್ಕಣ ಶಂಕಾ ಇತಿ ಉಚ್ಯತೆ ಕಿಂ ಕಿಂ ಜಾಯತೆ ಶಂಕಯ ವೈವರ್ಣ್ಯ ಕಂಪ ವೈಸ್ವರ್ಯ ವಿಸ್ವರತ ಸ್ವರಭೇದಃ ಇತಿ ಯದುಕ್ತಂ ತದೇವ ಪಾರ್ಶ್ವಾಲೋಕಃ ಆಸ್ಯ ಶೋಷಕೃತ್ ಆಸ್ಯಂ ಯದ್ ಮುಖಂ ಭವತಿ ತಸ್ಯ ಶೋಷಣ ಏವಂ ರೀತ್ಯಾ ಜಾಯತೆ ತಸ್ಯ ಉದಾಹರಣಂ ಭವತಿ ಪ್ರಾಣೇಶೇನ ಪ್ರಹಿತನಕರೇಷು ಅಂಕಗೇಷು ಅಂಗಕೇಷು ಕ್ಷಪಾಂತೆ ಜಾತಾತಂಕ ರಚಯತಿ ಚಿರಂ ಚಂದನಾಲೇಪನಾನಿ ಧತ್ತೆ ಲಾಕ್ಷಾ ಮಸಕೃದದರೆ ದತ್ತದಂತಾವಘಾತೆ ಕ್ಷಾಮಾಂಗೀಯಂ
चकितमभितश्चक्षुषी विक्षिपन्ति। अत्र नायिकायाः सखादि उपहासरूपार्थस्य तर्कणात् शङ्का इति उक्तम्। अग्रे स्मृतिः। सदृशज्ञानचिन्ताद्यैः भ्रूसमुन्नयनादिकृत् स्मृतिः पूर्वानुभूतार्थविषयज्ञानमुच्यते। सदृशज्ञानचिन्ताद्यैः सदृशज्ञानेन चिन्ता इत्यादिभिः भ्रूसमुन्नयनादिकृत् पूर्वानुभूतार्थविषयज्ञानं स्मृतिः इत्युच्यते। स्मरणमित्यर्थः स्मृतिः। यत् पूर्वम् अनुभूयते पूर्वं दृश्यते तस्यैव स्मरणं भवितुमर्हति। एकम् उदाहरणं ददाति तस्यैव रचना इयं। मयि सकपटं किञ्चित् क्वापि प्रणीतविलोचने किमपि नयनं प्राप्ते तिर्यग् विजृम्भित तारकम् स्मितमुपगतामालीं दृष्ट्वा सलज्जमवाञ्छितं कुवलयदृश स्मेरं स्मेरं स्मरामि तदाननम्। अस्मिन् पद्ये भावनावशेन पूर्वद्रष्ट नायिका मुखस्मरणात् स्मृतिभावः अत्र अङ्गीकृतः। अग्रे मतिः। नीतिमार्गानुसृष्टादेः अर्थनिर्धारणं मतिः। स्मेरता धृतिसन्तोषौ बहुमानश्च तद्भवाः। नीतिमार्गानुसृत्यादेः अर्थनिर्धारणं मतिः इति उच्यते। स्मेरता धृतिः सन्तोषः बहुमानं तस्मात् जायन्ते। असंशयं क्षत्रपरिग्रहक्षमा यदार्यमस्याम् अभिलाषि मे मनः सतां हि सन्देहपदेषु वस्तुषु प्रमाणमन्तःकरणप्रवृत्तयः। अत्र अनुमानेन शकुन्तलायाः क्षत्रियजातिपरिणययोग्यत्व निर्धारणात् मतिः इयं क्षत्रियैः परिग्रहीतुं योग्या वा न वा इति शङ्काया आसीत्। तेन नीतिमार्गानुसरणेन आर्यं मनः अभिलषति इति हेतोः तत्र सा क्षत्रियैः परिग्रहीतुं योग्या इति निर्णयः दुष्यन्तेन कृतः। तथैव व्याधिः। अग्रे व्याधिर्ज्वरादिः वाताद्यैः भूमीच्छा भूमीच्छोत्कम्पनादिकृत्। अत्र वाताद्यैः भूमीच्छोत्कम्पनादिकृत्। भूमीच्छा इत्युक्ते भूमौ पतितुम् इच्छा। उत्कम्पनं नाम वेपतुः कम्पनम् इत्यादि कारणीभूतः यः भवति भावः व्याधिः इति उच्यते। तत्र दाहमयत्वे भूमीच्छादयः, शैत्यमयत्वे उत्कम्पनादयः। एतस्य उदाहरणं तु स्पष्टमेव इति वदति। उदाहरणपद्यं तु न दत्तम्। त्रासः। निर्घात विद्युदुल्काद्यैः त्रासः कम्पादिकारकः। निर्घात विद्युत् उल्का इत्याद्यैः यः कम्पं जनयति सः त्रासः इति उच्यते। परिस्फुरन् मीनविघट्टितोरवः। सुराङ्गनास्त्रासविलोलद्रष्टयः। उपाययुः कम्पितपाणिपल्लवाः सखीजनस्यापि विलोकनीयताम्। अत्र मीनविघट्टनात् पाणिकम्पकारी भवति त्रासः इति उच्यते। अग्रे व्रीडा। धार्ष्ट्याभावो व्रीडा वदन अनमनादिकृत्। वदनानमनादिकृत् दुराचारात्। दुराचारात् वदन आनमनादिकृत्। धार्ष्ट्याभावः व्रीडा लज्जा। धार्ष्ट्यं यदि अस्ति तर्हि दुष्कार्यं कृतं चेदपि लज्जा नानुभूयते, परन्तु अत्र दुराचारात् या लज्जा जायते सा व्रीडा इति भावः उक्तः अत्र।
तत्र मयि सकपटम् इत्यादि पद्यं यत् पूर्वम् अस्माभिः पठितं तदेव अस्यापि उदाहरणं भवति। नायकदर्शनात् नायिकायाः वदनानमनकारिणी व्रीडा, तेन यत् दुष्कार्यं कृतं तद्दृष्ट्वा तस्याः लज्जा जाता व्रीडा। अग्रे हर्षः। हर्षस्तु इष्टावाप्तेः मनःप्रसादः अश्रुगद्गदादिकरः। इष्टावाप्तेः अश्रुगद्गदादिकरः मनःप्रसादः हर्षः। तस्य उदाहरणं भवति समीक्ष्य पुत्रस्य चिरात् पिता मुखम् निधानकुम्भस्य यथैव दुर्गतः मुदा शरीरे प्रबभूव नात्मनः पयोधिरिन्दूदयमूर्छितो यथा। अत्र पुत्रस्य चिरात् दर्शनेन पितुः यादृशः हर्षः जातः तस्य वर्णनम् अत्र कृतमस्ति। तथैव असूया। असूयान्यगुणर्धीनाम् औद्धत्यात् असहिष्णुता दोषोद्घोष भ्रू विभेदावज्ञा क्रोधेङ्गितादिकृत् इत्यादि तत् जनयति। औद्धत्यात् अन्यगुणानाम् अथवा अन्यवृद्धीनाम् अभ्युदयः यदि भवति तस्य असहिष्णुता। अमरकोशेऽपि उक्तमस्ति असूया दोषारोपो गुणेष्वपि इति। अन्येषां गुणः अपि न सह्यते। दोषोद्घोष भ्रू विभेद अवज्ञा क्रोधेङ्गित इत्यादीनि भवन्ति। अथ तत्र पाण्डुतनयेन सदसि विहितं मधुद्विषः मानमसहत न चेदिपतिः परवृद्धिमत्सरि मनोहि मानिना इत्येतत् तस्य उदाहरणं भवति। अत्र श्रीकृष्णस्य सम्मानसम्पत्तेः असहिष्णुत्वं शिशुपालस्य। अग्रे विषादः। उपायाभावजन्मा तु विषादः सत्त्वसंक्षयः निश्वासोच्छ्वासहृत्ताप सहायान्वेषणादिकृत्। उपायाभावजन्मा सत्त्वसंक्षयः विषादः। निश्वास उच्छ्वास हृत् ताप सहायान्वेषण इत्यादि जायते। यदा विषादः जायते तदा तस्य एकम् उदाहरणम्। एषा कुटिलघनेन चिकुरकलापेन तव निबद्धा वेणी मम सखी दारयति दशति आयासयति आयसयष्टिरिव कालोरगीव हृदयम्। अत्र विषादस्य एतत् उदाहरणं भवति। विरह संताप निवारणोपायाभावात् विषादः अत्र उच्यते। अग्रे धृतिः। ज्ञानाभीष्टागमाद्यैस्तु सम्पूर्णस्पृहता धृतिः सौहित्य वचनोल्लास सहास प्रतिभादिकृत्। ज्ञानाभीष्टागमाद्यैः सम्पूर्णस्पृहता उच्यते धृतिरिति। सौहित्य वचनोल्लास सहास प्रतिभादिकृत् भवति अयं भावः। कृत्वा दीननिपीडनां निजजने बद्ध्वा वचो विग्रहम् नैवालोच्य गरीयसीरपि चिरादामुष्मिकीर्यातनाः द्रव्यौघाः परिसञ्चिताः खलु मया यस्याः कृते साम्प्रतम् नीवाराञ्जलिनापि केवलमहो सेयं कृतार्था तनुः। अत्र तत्त्वज्ञानेन नीवारेणापि पूर्णकामना यद् भवति अतः धृतिः इति उच्यते। अग्रे चपलता। मात्सर्यद्वेषरागादेः चापल्यं तु अनवस्थितिः तत्र भर्त्सन पारुष्य स्वच्छन्दाचरणादयः। मात्सर्यद्वेषरागादेः अनवस्थितिः चापल्यमिति उच्यते। तत्र भर्त्सन पारुष्य स्वच्छन्दाचरणादयः भवन्ति। तस्य उदाहरणम्। अन्यासु तावदुपमर्दसहासु भृङ्ग लोलं विनोदय मनः सुमनोलतासु मुग्धामजातरजसं कलिकामकाले व्यर्थं कदर्थयसि किं नवमालिकायाः। अत्र हठकामुकस्य रागवशात् स्वच्छन्दाचरणहेतुभूतं मनसः अस्थिरतारूपं
चापल्यम् इति उच्यते। चञ्चलता इत्यर्थः चापल्यम्। अग्रे ग्लानिः रत्यायास मनस्ताप क्षुत्पिपासादि संभवा। ग्लानिः निष्प्राणता कंप कार्श्यानुत्साहतादिकृत्। रति आयास पुनः मनस्ताप क्षुत् पिपासा इत्यादिभिः जायते अयं भावः। कंप कार्श्य अनुत्साह इत्यादि जनयति। निष्प्राणता ग्लानिः इति उच्यते। उदाहरणं किसलयमिव मुग्धं बन्धनात् विप्रलूनम्। हृदय कुसुमशोषी दारुणो दीर्घशोकः। क्लपयति परिपाण्डु क्षाममस्या शरीरं शरदिज इव घर्मः केतकी गर्भपत्रम्। अत्र मनस्तापसंभवा कार्श्यकारिणी देहदुर्बलता सीतायाः ग्लानिः इत्युक्तः। अग्रे चिन्ता ध्यानं चिन्ता हितानाप्तेः शून्यताश्वासतापकृत्। हित अनाप्तेः हितं न प्राप्तमिति हेतोः शून्यता श्वास तापकृत् ध्यानं यद् भवति चिन्ता इत्युच्यते। उदाहरणं भवति कमलेन विकसितेन संयोजयन्ती विरोधिनं शशिबिम्बम्। करतलपर्यस्तमुखी किं चिन्तयसि सुमुखी अन्तराहितहृदया। अत्र हितस्य प्रियसंगमस्य अप्राप्तेः चिन्ता इत्युक्तम्। अग्रे तर्कः तर्को विचारः सन्देहात् भ्रूशिरोऽङ्गुली नर्तकः। तत्र सन्देहात् भ्रू शिरः अङ्गुली इत्यादीनां नर्तकः चालकः। विचारः यः भवति तर्कः इति उच्यते। किं रुद्धः प्रियया इत्यादि पूर्वं यत् पद्यं दृष्टमस्माभिः तदेव अस्य उदाहरणं भवति। एते 33 व्यभिचारिभावाः इति यदुक्तं तत् उपलक्षणम् इति वदति अयम्। रत्यादयोऽपि अनियते रसे स्युः व्यभिचारिणः। रत्यादयः वस्तुतः स्थायीभावत्वेन परिगणिताः रतिः हासः शोकः इत्यादि। किन्तु अनियते रसे रसः यदि नियतः नास्ति तदा रत्यादयः अपि व्यभिचारित्वेन परिगण्यन्ते इत्युक्तमस्ति। तद् विवृणोति वृत्तौ। शृङ्गारे अनुच्छिद्यमानतया अवस्थानात् रतिरेव स्थायी शब्दवाच्या। शृङ्गाररसः यत्र भवति अनुच्छिद्यमानतया नाम प्रधानतया भावान्तरेण उच्छेत्तुम् अशक्यतया अविच्छिन्नभावेन अवस्थानात् रसास्वादपर्यन्तं भवति इति हेतोः। रसास्वादपर्यन्तं यद् भवति तत्र रतिः स्थायी भवति। स्थायिनः लक्षणं तु एवमेव उक्तमस्ति। अविरुद्धैर्विरुद्धैर्या भावैः विच्छिद्यते रसः आत्मभावं नयत्याशु सस्थायी लवणाकरः इति। आरम्भात् अन्त्यपर्यन्तमपि यः भावः स्थायी भवति स्थायीरूपेण तिष्ठति विच्छेदः न जायते तादृश रत्यादिः रसपर्यन्तं गच्छति इति हेतोः स्थायित्वेन स्वीक्रियन्ते परिगण्यन्ते। हासः पुनः उत्पद्यमानः व्यभिचार्यैव परन्तु तत्र हासः शृङ्गारानुकृतिर्हास्यः इति अस्ति। तथा यदुक्तमस्ति तदनुसारं हासस्तु तदा तदा जायते पुनः गच्छति तदा हासः तत्र स्थायी इति नोच्यते परन्तु व्यभिचारित्वेन परिगण्यते। यद्यपि हासः स्थायी एव रतिः हासः शोक इत्यादि यदुक्तमस्ति हास्यरसस्य स्थायीभावत्वेन किन्तु उत्पद्यते पुनः निलीयते इति हेतोः स्थायीरूपेण न तिष्ठति इति हेतोः हासः तत्र शृङ्गारे प्रधाने सति हासस्तु स्थायित्वेन न परिगण्यते किन्तु व्यभिचारित्वेन। तत्र व्यभिचारी लक्षणयोगात् व्यभिचारी भावस्य यद् लक्षणम् उक्तमस्ति विशेषात् आभिमुख्येन चरन्ति इति पूर्वमुक्तम्। तादृशलक्षणमेव तत्र संगच्छते स्थायित्वं तु न संगच्छते इति हेतोः तादृशस्थलेषु हासादयः
स्थायी भावत्वेन न परिगण्यन्ते किन्तु व्यभिचारि भावत्वेन परिगण्यन्ते। तदुक्तं रसावस्थः परं भावः स्थायितां प्रतिपद्यते इति पूर्वमुक्तमस्ति। तत् कस्य स्थायिनः कस्मिन् रसे सञ्चारित्वम् इत्याह एतस्य किञ्चित् विवरणं करोति। यतोहि ये रत्यादिभावाः स्थायित्वेनैव अस्माभिः नाम काव्यशास्त्रे स्वीकृताः व्यभिचारिणः इति 33 भावानां तु व्यभिचारित्वम् उक्तमेव, किन्तु स्थायिभावानामपि व्यभिचारित्वम् इति कश्चन विशेषः विचारः। अत एव तस्य विषये किञ्चित् वदति। शृङ्गारवीरयोर्हासः वीरे क्रोधस्तथा मतः शान्ते जुगुप्सा कथिता व्यभिचारितया पुनः इत्याद्यन्यत् समुन्नेयं तथा भावितबुद्धिभिः। शृङ्गारवीरयोः हासः शृङ्गाररसे प्रधाने अथवा वीररसे रसप्रधाने काव्ये हासः स्थायी न भवति, सञ्चारी भावः भवति, व्यभिचारी भावः। तथैव वीरे वीररसः यदि प्रधानः तर्हि क्रोधः तत्र स्थायी न भवति किन्तु व्यभिचारी भवति। शान्तरसे व्यभिचारितया पुनः जुगुप्सा जुगुप्सा भावः वस्तुतः तत्र स्थायित्वेन परिगणितः किन्तु अत्र व्यभिचारी भवति। शान्तरसः यदि स्थायी वर्तते प्रधानः वर्तते। तथा भावितबुद्धिभिः भावितबुद्धिभिः नाम विद्वद्भिः परिष्कृतमतिभिः अन्यदपि एवमेव ज्ञेयम्। कस्यापि रसस्य प्राधान्ये अन्यस्य कस्यापि स्थायी भावस्य प्रसक्तिः यदि अस्ति तर्हि तत्र तत्तु स्थायित्वेन न परिगण्यते, व्यभिचारित्वेन परिगण्यते इत्येतावदेव अत्र विषयः। अग्रे स्थायी भावाः अविरुद्धा विरुद्धा वा यं तिरोधातुमक्षमाः आस्वादाङ्कुरकन्दोऽसौ भावस्थायी इति सम्मतः। अविरुद्धाः वा भवन्तु विरुद्धाः वा यं तिरोधातुम् अक्षमाः आस्वादाङ्कुरकन्दः भवति असौ भावः स्थायी इति सम्मतः। अस्य स्थायित्वम् एवं भवति यत् आरम्भात् अन्त्यपर्यन्तम् अविच्छेदेन भवति इति हेतु। तदेव अस्य स्थायित्वे कारणं भवति। स्थायी भावस्य भेदाः यदुक्तं स्रक्सूत्रवृत्त्या भावानाम् अन्येषाम् अनुगामकः न तिरोधीयते स्थायी तैरसौ पुष्यते परम्। तत्र मालान्तर्गत सूत्र सादृश्ये अनुभावादीनां समाप्तिं यावद् अनुगमनकारी स्थायी भावः तैः अन्यैः न तिरोधीयते परन्तु पुष्टिमेव प्राप्यते, तेन सः स्थायी इति उक्तः। स्थायी भावस्य भेदाः रतिर्हासश्च शोकश्च क्रोधोत्साहौ भयं तथा जुगुप्सा विस्मयश्चेत्यष्टौ प्रोक्ता शमोऽपि च। रतिः हासः शोकः क्रोधः उत्साहः भयं जुगुप्सा विस्मयः इति अष्टौ प्रोक्ताः। शमोऽपि च शमः इति शान्तरसस्य स्थायी भावः किञ्चित् पृथगुक्तः। यतोहि वयं जानीमः काव्यशास्त्रे शान्तरसः रसत्वेन अङ्गीकरणीयो वा न वा इति विवादः बहुत्र प्रचलित एव। आलङ्कारिकानां मध्ये अस्मिन् विषये ऐकमत्यं नास्ति। केचन अङ्गीकुर्वन्ति केचन न अङ्गीकुर्वन्ति। तत्र रतिः मनोनुकूलेऽर्थे मनसः प्रवणायितं वागादिवैकृतैः चेतो विकासः हास इष्यते। मनोनुकूले अर्थे मनसः प्रवणायितं रतिः इति उच्यते। वागादिवैकृतैः चेतो विकासः वाक् इत्यादीनां विकृतिः विकारः विकृताङ्गवचो वेशैः हास्यकारी इति उच्यते विदूषकः। अनौचित्येनैव इदं जायते। वागादिवैकृतैः चेतो विकासः हासः इति उच्यते। इष्टनाशादिभिः चेतो वैक्लव्यं शोकशब्दभात्।
पुनः तत्र शोकः उच्यते इष्टनाशादिभिः चेतसः वैक्लव्यम्। प्रतिकूलेषु तैक्ष्ण्यस्य अवबोधः क्रोधः इष्यते। प्रतिकूलेषु ये अनुकूलाः न भवन्ति तेषु तीक्ष्णता तस्य अवबोधः क्रोधः इति उच्यते। कार्यारम्भेषु संरम्भः स्थेयानुत्साहः उच्यते। कार्यारम्भेषु स्थेया नाम स्थिरतरः उत्साहः इति उच्यते। रौद्रशक्त्या तु जनितं चित्तवैक्लव्यदं भयम्। रौद्रशक्त्या यत् जनितं चित्तस्य विक्लवः तत्तु भयमिति उक्तम्। दोषेक्षणादिभिः गर्हा जुगुप्सा विस्मयोद्भवः विविधेषु पदार्थेषु लोकसीमातिवर्तिषु विस्फारश्चेतसो यस्तु स विस्मय उदाहृतः शमो निरीहावस्थायां स्वात्मविश्रामजं सुखम्। दोषेक्षणादिभिः दोषदर्शनादिभिः विषयोद्भवा गर्हा जुगुप्सा इति उच्यते। विविधेषु लोकसीमातिवर्तिषु पदार्थेषु अलौकिकेषु यः चेतसः विस्फारः सः विस्मयः इत्युदाहृतः। यत् लोके सामान्यतः न दृश्यते तद्यदि जायते तर्हि विस्मयः भवति। निरीहावस्थायां स्वात्मविश्रामजं सुखं यद् भवति शमः इति। निरीहा नाम सर्वासाम् इच्छानां त्यागः। ईहा नाम इच्छा। सर्वासाम् इच्छानां त्यागे यत् आत्मविश्रान्ति आत्मारामत्वं यद् आत्मनि एव अस्माभिः सुखम् अनुभूयते स शमः इति उच्यते। शान्तरसस्य स्थायी भावः। कानिचन उदाहरणानि दीयन्ते। मालती माधवे रतिः, लटकमेलके हासः, रामायणे शोकः, महाभारते शमः एवं अन्यत्रापि ज्ञेयम्। एते हि एषु अन्तरा उत्पद्यमानैः तैः विरुद्धैः अविरुद्धैश्च भावैः अनुच्छिन्नाः प्रत्युत परिपुष्टा एव सहृदयानुभव सिद्धाः। यदुक्तं मालती माधवे रतिः कुत्रापि तस्य भावस्य विच्छेदः नास्ति। तथैव रामायणेपि शोकस्य अत एव तेषां पुष्टिः एव तत्र जाता इति हेतोः तेषां स्थायित्वमत्र सङ्गच्छते। किञ्च नानाभिनयसम्बन्धान् भावयन्ति रसान् यतः तस्माद् भावा अमी प्रोक्ताः स्थायी संचारी सात्विकाः। यतः नानाभिनयसम्बन्धान् रसान् भावयन्ति तस्मात् अमी स्थायी संचारी सात्विकाः भावाः प्रोक्ताः। रसान् भावयन्ति इति भावाः किन्तु स्थायी संचारी सात्विक इति शब्दाः तत्र सन्दर्भानुसारं योज्यन्ते। सत्त्वाद् भवाः इति सात्विकम् एवम् इत्यादि। स्थायी रूपेण आरम्भाद् अन्त्यपर्यन्तं भवति इति स्थायी। रसाभिमुख्येन सञ्चरन्ति इति सञ्चारिणः एवम् इत्यादि। परन्तु सर्वेपि भावाः। यदुक्तं सुखदुःखादिभिः भावैः भावस्तद्भावभावनम्। तत्र सुखदुःखादिभिः नाम काव्यनाट्ययोः दुष्टनिग्रहः शिष्ट अनुग्रहः इत्यादि यत् प्रतिपादनं भवति तत्र क्वचित् सज्जनपीडनादि प्रदर्शनेन दुःखमपि भवति। एवं शान्त्यादीनामपि ग्रहणं भवति आदिपदेन। एतादृशभावैः तद्भावभावनं सामाजिकानां तन्मयत्वप्रतिपादनं यद्वर्तते अत एव विभावादिसमुदायः भावसंज्ञकः इति उच्यते। तदनन्तरं रसस्य भेदान् वक्ति। शृङ्गार हास्यकरुण रौद्रवीर भयानकाः बीभत्सोद्भूत इत्यष्टौ रसा शान्तस्तथा मतः। एवं शृङ्गार हास्य करुण रौद्र वीर भयानकाः बीभत्सः अद्भुतः इति अष्टौ रसाः भवन्ति तथा शान्तः मतः। शान्तरसः पृथगेव उक्तः। पूर्वं यथा शमः पृथगुक्तः आसीत् शान्तस्य स्थायी भावः तत् पूर्वं यदुक्तं मया तदेव अत्रापि कारणं। शान्तरसस्य अङ्गीकरणं भवेत् न वा इति वादः। तत्र शृङ्गारः शृङ्गं हि मन्मथोद्भेदः तदागमनहेतुकः उत्तमप्रकृतिप्रायो रसशृङ्गार इष्यते। तत्र
मन्मथोद्वेदः शृङ्गं तदागमनहेतुकः उत्तमप्रकृतिप्रायः शृङ्गारः रसः इति इष्यते। परोढां वर्जयित्वा तु वेश्यां चाननुरागिणीम् आलम्बनं नायिका स्युः दक्षिणाद्याश्च नायकाः। अस्मिन् शृङ्गाररसे परोढां नाम अननुरागिणी वेश्यां तु वर्जयित्वा नायिकाः दक्षिणाद्याः नायकाः आलम्बनं स्युः, आलम्बन विभावाः। चन्द्र चन्दन रोलम्ब ऋताद्युद्दीपनं मतं भ्रूविक्षेप कटाक्षादिः अनुभावः प्रकीर्तितः। चन्द्र चन्दन रोलम्ब ऋतादि उद्दीपन विभावः इति उच्यते अस्य शृङ्गाररसस्य। तथैव भ्रूविक्षेप कटाक्षादिः अनुभावः इति उक्तः। त्यक्त्वौग्र्यं मरणालस्य जुगुप्सा व्यभिचारिणः स्थायीभावो रतिश्यामवर्णोऽयं विष्णुदैवतः। औग्र्य मरण आलस्य जुगुप्साः त्यक्त्वा अन्ये सर्वेपि अस्य व्यभिचारिणः भवितुम् अर्हन्ति। स्थायीभावस्तु रतिः शृङ्गारस्य। अस्य रसस्य वर्णः श्यामवर्णः, दैवतं विष्णुः। शून्यं वासगृहम् इत्यादि यत् अमरुशतके यद् वर्तते तद् अस्य उदाहरणं भवति। पूर्वं तु यत् काव्यलक्षणम् उक्तम् अनेन प्रथमपरिच्छेदे तत्र रसस्य एतदेव उदाहरणं दत्तमस्ति। तत्र उक्तस्वरूपः पतिः, उक्तस्वरूपा च बाला, आलम्बन विभावौ परस्परं। शून्यं वासगृहम् उद्दीपन विभावः, चुम्बनम् अनुभावः, लज्जा हासौ व्यभिचारिणौ एतैः अभिव्यक्तः सहृदय विषयो रतिभावः शृङ्गाररसत रूपतां भजते। स्थायी भावो रसस्मृतः इत्युक्तेः अनुसारम्। तद् भेदौ शृङ्गाररसस्य भेदौ द्वौ विप्रलम्भोत संभोग इत्येषद् विविधो मतः। विप्रलम्भः अतः संभोगः इति एषः द्विविधः मतः शृङ्गाररसः। तत्र यत्र तु रतिः प्रकृष्टा नाभीष्टमुपैति विप्रलम्भोऽसौ, यत्र रतिः प्रकृष्टा भवति अभीष्टं न उपैति असौ विप्रलम्भः शृङ्गारः इति उच्यते। अभीष्टं नाम नायकं, नायिकायाः अभीष्टं नायकः भवति, नायकस्य अभीष्टा नायिका भवति, एवं परस्परं। तेन अभीष्टं नाम नायकं नायिकाम्वा इति स्पष्टीकृतमस्ति वृत्तौ। स च पूर्वरागमान प्रवास करुणात्मकश्चतुर्धा स्यात्। सः विप्रलम्बः चतुर्धा भवति। पूर्वरागः मान प्रवास करुणात्मकः, पूर्वरागात्मकः मानात्मकः प्रवासात्मकः करुणात्मकः इति चतुर्धा भवेत्। तत्र पूर्वरागः श्रवणात् दर्शनाद्वापि मिथः संरूढरागयोः दशाविशेषो यो अप्राप्तौ पूर्वरागस्य उच्यते। श्रवणात् दर्शनात् वा अपि मिथः संरूढरागयोः अप्राप्तौ यः दशाविशेषः भवति सः पूर्वरागः इत्युक्तः। श्रवणं तु भवेत् तत्र दूतबन्दिसखीमुखात्, इन्द्रजाले च चित्रे च साक्षात् स्वप्ने च दर्शनम्। तत्र श्रवणं तु दूतबन्दिसखीमुखात् भवेत्, दर्शनं च इन्द्रजाले चित्ते स्वप्ने साक्षात् च भवति। अभिलाषश्चिन्ता स्मृति गुणकथनोद्वेग संप्रलापाश्च उन्मादोऽथ व्याधिर्जडता मृतिरिति दशात्र कामदशाः। अत्र अभिलाषः, चिन्ता, स्मृतिः, गुणकथन, उद्वेग, संप्रलापः, उन्मादः, व्याधिः, जडता, मृतिः इति दश कामदशाः भवन्ति। अभिलाषः स्पृहा चिन्ता प्राप्त्युपायादि चिन्तनम्, उन्मादश्च अपरिच्छेदश्चेतनाचेतनेष्वपि। तत्र स्पृहा अभिलाषः, प्राप्त्युपायादि चिन्तनं चिन्ता, चेतनाचेतनेषु अपि अपरिच्छेदः उन्मादः, चेतसः भ्रशं भ्रमणात् अलक्ष्यवाक् प्रलापः, अलक्ष्यवाक् प्रलापस्यात् चेतसो भ्रमणात् भ्रशम्। व्याधिस्तु दीर्घनिश्वास पाण्डुता क्रशतादयः,
जडता चेष्टत्वम् अङ्गानां मनसस्तथा चेतसः भ्रशंभ्रमणात् अलक्ष्यवाक् प्रलापः इत्युच्यते दीर्घनिश्वास पाण्डुता क्रशतादयः तु व्याधिः अङ्गानां तथा मनसः हीनचेष्टत्वं जडता इत्युक्तम् अन्यत् सर्वमपि स्पष्टम् इत्युक्तम् क्रमेण तस्य उदाहरणानि अनेन प्रतिपाद्यन्ते तत् वयम् अग्रिमपाठे पश्यामः सर्वेभ्यः धन्यवादाः।